नमः शिवायेति बीजं शिवतैति शक्तिः महादेवाय लगा श्री सांब सदाशिव प्रसाद बल श्री रुद्र जपि योगः अष्टोत्तरात्मने नमः मास्यात्मने मध्यमाभ्यान्माः निरोधवसुगन्धात्मने अनामिकाभ्यान्माः शिरसे निरोधबन्धात्मने ध्वजाय जगो ज्योतिष्टोमात्मने नेत्रत्रयाय भूषणे सर्वकृत्वात्मने अस्त्राय भटे ऊर्ध्वविश्वरो आपादवस्थभुवन ब्रह्माण्डभाविष्य ज्योतिष्लिङ्गबौलिविलसत्पूर्वातामृतैः अस्तोकामृतमेकमीशमनिशं रुद्रान् जपन्य ध्रुवतं विप्रो विषिञ्जे शिवं ब्रह्माण्डदेहामरुजावासमाना भुजङ्गीः खण्डे काला खवर्ता कलिकला रुद्रा प्रयच्छन्तु सौख्यं पञ्चमे मयमे प्रियमेनु कामस्तमे काममे सौख्यमे भद्रं श्रेयश्चमे वस्यश्चमे द्रविणञ्चमे यन्दाचमे दत्तामे क्षेमश्चमे धृतिश्चमे विश्वञ्चमे महश्चमे संविश्चमे ज्ञातृञ्चमे मे प्रसूक्षमे क्षीरञ्चमे लयश्चमे रथञ्चमे मृतञ्चमे यक्ष्मञ्चमे नामयश्चमे जीवातश्चमे दीर्घायुत्वञ्चमे अनमित्रञ्चमे मे सुखञ्चमे मे सुषाचमे सुदिनञ्चमे ॐ शान्ति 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 स्वाहा। ॐ भगवते रुद्राय नमस्ते संयमोतो दैशवे नमः नमस्ते दण्डने बाहुभ्यामुदते नमः शिवं भवते तनुः स्वाहा शिवासरव्यायातपतया नो याति रुद्र शिवा तनोर घोरा पापकाशिनी शयानस्तन वासन्तमि स्वाहा यामिषिङ्गिरिसन्दः वर्षस्तवे शिवत्रताङ्गुरुमागिकुण्ठे पुरुषते शिवसाक्षावतामि स्वाहा नस्तमसद्धिपते चतुष्पदे विश्वं पुष्टं ग्रामी अस्मिन् दृढानो रुद्रतमो मेस्तीराय नमः धीमते ओमहं ओम नित्यं जयो चमनुराजते तदस्यामृतप्रणीतो याति तनोरपापदासिनी स्तनसन्दमयागिरिजागति यामिषङ्गिरिसन्दहस्तेऽभिवर्षस्तवे शिवाङ्गिरिसामागिगते शिवे अद्य वो भूतानि सदर्शयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय अथो ये अस्य सत्त्वामहं तेभ्यो करं नमः प्रमुञ्चधन्वनशुम्भयोरात्रियोग्या याश्च देहस्तैषवपराता भगवो वप स्वाहा अवदत्यविष्णुं सहस्राक्षसे तीर्थसद्यानामुखा सुमना भव विद्यं जनकवर्धिनोऽभिसञ्जोभानवागमुत अनेशन्नशेषमापुरेक्षणि याते हेतुर्नीदृष्टमास्ते बभूवते तनः तया अस्मान् विश्वदस्मयक्मया परिभुज नमस्ते अस्वायुधायानाददाय विष्णवे उभाभ्यामुदते नमो भागुभ्यां तव तन्वने हरिते तन्मनो हेतिरस्मान् विश्वदाः अतो ये शिशिस्तवारे अस्मन्यते हितं स्वाहा नमस्ते विश्वेश्वराय महादेवाय त्र्यंबकाय त्रिपुरां जगाय त्रिकालाग्निकालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय शिवाय श्रीमहादेवाय ते नमो नमः स्वाहा नमो हिरण्यभागते नान्ये दिशाञ्जपतये नमो तेभ्यो हरिभ्यः पशूनां पतये नमो नमः सहस्राय ऋषिमते पत्नीनां पतये नमो नमः प्रजाय विद्याधिनीनाना पतये नमो नमो हरिगे पवनीतिके पुष्टां पतये नमो नमो अवस्य हेतां पतये नमो रुद्राय तथाविने तां पतये। पतये नमो नमः दूताय हंस्याय वनानां पतये नमो नमो रोगिताय सपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय वृक्षाणां पतये नमो नमो भुवन्तये वारिमस्कृताय औषधीनां पतये नमो नमो उच्चैर्घोषाय गृह्यते पत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वानां पतये नमो नमः स्वाहा। नमः सकवानाय निर्व्याधिनां व्याधिनीनां पतये नमो नमः खगभाय निषङ्गिने सेनानां पतये नमो नमो निषङ्गिने युधिपते तस्कराणां पतये नमो वञ्चते परिवञ्चते साधूनां पतये नमो नमो विचेरवे परिसराय पतये नमो नमः श्रीकाभ्यो जिगागुंसभ्यो कृष्णतां पतये नमो नमो शिवजरं नमो नमः पतये नमो नमः नमो नमः नमो नमो विद्याभ्यस्य वो नमो नमः आसीनेभ्यस्य यानेभ्यस्य वो नमो नमः सुभद्भ्यो जागृत्यस्य वो नमो तिष्ठभ्यो दाभ्यस्य वो नमः समाभ्यस्य वो नमो नमो अश्वेभ्यो अश्वपतिभ्यस्य वो नमो नमः स्वाहा। नमः व्याधिनीभ्यो विविध्यं दिनेभ्यस्य नमो नमः उगनाभ्यस्त्रिभुमतीभ्यस्य वो नमो नमः गृह्येभ्यो गृह्यपतिभ्यस्य वो नमो नमो व्रातेभ्यो व्रातपतिभ्यस्य वो नमो नमो घेभ्यो गणपतिभ्यस्य वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यस्य वो नमो नमो महद्भ्यः खण्डकेभ्यस्य वो नमो नमो रथिभ्यो रथेभ्यस्य वो नमो नमः रथेभ्यो रथपतिभ्यस्य वो नमो नमः सेनाभ्यः सेनाभ्यस्य वो नमो नमः क्षत्रेभ्यः सङ्ग्रहेतृभ्यस्य वो नमो नमः तक्षभ्यो रथकारेभ्यस्य वो नमो नमः कुलालेभ्यः कर्मारेभ्यस्य वो नमो नमः पुण्येभ्यो निषादिभ्यस्य वो नमो नमः इषकृभ्यो गन्धकृभ्यस्य वो नमो नमो मृगेभ्यः शनिभ्यस्य वो नमो नमः स्वभ्यः स्वमदिभ्यस्य वो नमो नमः स्वाहा। नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च श्रीगण्डाय च नमः कवर्दिने च वृत्तकेशाय च नमः सहस्राक्षाय च सदधन्वने च नमो गिरिशाय च शिविविष्टाय च नमो मीदुष्टमाय शेषुमते च नमो हृस्वाय च वामनाय च नमो भगते च वर्षीयसे च नमो वृद्धाय च संहृद्वने च नमो अग्र्याय च प्रथमाय च नमः आसमेशाधिराय च नमः शीघ्र्याय च शीघ्राय च नमो ऊर्म्याय च वत्सव्याय च नमः स्रोतस्याय च दीर्घाय च स्वाहा। नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च वकल्पाय च नमो जगन्याय च बुद्धियाय च नमः शोभ्याय च प्रतिसर्गाय च नमो याम्याय च क्षेम्याय च नमो उर्वराय च खल्याय च नमः श्लोक्याय च आर्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषाय च आशुराय च नमः राय च वृद्धते च नमो वर्मिणे च वरोतिने च नमो भिद्दिने च कटे च नमः श्रुताय च श्वेताय नमो नमः स्वाहा। नमो धनुव्याय च हनन्याय च नमो धृष्णवे च प्रमथाय च नमो धूताय च प्रहिताय च नमो निषङ्गिने च सुधिमते च नमः तेष्णे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च च नमः श्रुत्याय रस्याय च नमो नाथ्याय च वैसन्दाय च नमः कूप्याय च वश्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तपाय च वाप्याय रेष्म्याय च वास्तवाय च वायुवाय च नमः स्वाहा। ॐ नमः सोमाय च रुद्राय च नमः साय च रुणाय च नमः साय च पशुपतये च नमः उग्राय च भीमाय च नमः देवताय च धूताय च नमो हंत्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमः साराय नमः संभवे च मयोभवे च नमः शङ्कराय च मयस्कराय च ॐ नमः शिवाय च शिवतराय च नमः शिवाय नमः प्रवाक्याय च नमो नमः स्वाहा। नमः हिरण्याय च प्रवराय च नमः किगुंशिलाय च नमः च नमः पागुंसभ्याय। भव्याय च रसस्याय च नमः शुष्याय च हरित्याय च नमो लोभ्याय च लभ्याय च नमो ऊर्म्याय च सूर्याय च नमः पर्ण्याय च वर्णसभ्याय च नमो बहुरमाणाय च विघ्नते च नमः आक्षितते च प्रक्षितते च नमो वक्षिरिकेभ्यो देवानां नमो वक्षिनकेभ्यो नमो वक्षिवक्षेभ्यो नमः निर्घतेभ्यो नमः वक्षेभ्य स्वाहा। प्रापीयन्त दरिद्रं नीललोहित येषां पुरुषाणां येषां वशूनां मा भेर्मा रोमो येषां किञ्चनामवते या ते रुद्र शिवा तनो शिवा विश्वाहभेषजे शिवा रुद्रस्य भेषजे तया रोगणदिवसे इमागुं रुद्राय नमसे वर्तिने क्षेत्रीयाय प्रबलामहे मच एतानः समसद्विपते चतुष्पते विश्वं पुष्टं ग्रामी अस्मिन् अनातुरा मृडानो रुद्रोतनो मयस्कृते क्षेत्रीयाय नमसा विधीमते यच्छञ्जयो इति पिता ततस्यामतो प्रणीतो स्वाहा। रुद्ररीषः मानस्तोके तनयेमान आयुषिमानो गोषमानो स्वेषरीषः वीरान्मानो रुद्रपापितो मतिरभिष्मन्तो नमसा विधेमते आराते गोग्न उदभूरुषग्ने क्षेत्रीराय रक्षाक्षणोऽतिदेव प्रोक्यताजन शर्म यच्च त्रिवर्गाः सुखी सुगर्गर्दशतं गन्धोहस्रमुग्रं विडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निभवन्तु सेनाः परिणो रुद्रस्य हेतर्वरिद्वेषमतिरको श्रीरामभगवत्यस्तनुत्वमीत्वस्तोकाय मृडय वीरुष्टमन परमे वृक्षायुधाय कृत्तिं वधान आचरण विप्रतागति यास्ते सा नो भगवत्पराची मुखाकृते स्वाहा। सहस्रशो ये रुद्रादिभूम्याः तेषां सहस्रयो जने वसन्वानि तन्नसि अस्मिन्नहत्यर्णवे अन्तरिक्षे भवाति नीलग्रीवासिगन्धादिवगुरुद्राः ये वृत्तेषु सत्यैराणि ये भूतामधिपतयो विशिलासकवर्तिनाः ये अन्ये सुनित्यन्ति पात्रेषु विपन्नान् ये पदां प्रतिरक्षय ऐलभृता यजिराः ये तीर्थानि प्रचरन्ति श्रितामङ्कोमि शङ्किनाः ये एतावन्तस्य भूयागुं तस्य दिशो रुद्रावितस्थिरे तेषां सहस्रयो जने वदन्वानि सन्मसि स्वाहा। अस्मिन् नमो रुद्रेभ्यो ये पृथिव्या ये अन्तरिक्षे ये दिविदेशामन्नं वातर्वर्षविषमस्तेभ्यो दश प्राच्यर् दश दक्षिणा दश प्रदेशे दशोदीचे दशोत्वास्तेभ्यो नमस्ते नो निलयन्ति ते यं कृष्ण यस्य नोद्देशितं भोजं ददामि स्वाहा। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धना उर्वार्कमिव बन्धना मृत्योर्मुक्षीयमामृता स्वाहा। यो रुद्रो अग्नो योऽप्से ओषधीषु यो रुद्रा विश्वा भुवना विवेश तस्मै रुद्राज नमोऽस्तु स्वाहा। समोष्टिः अस्मिषुधं वायो विश्वस्य क्षेति मेषतस्य यक्ष्वा महेशो मनसाय रुद्रं नमो देवमसुरन्दुवस्य स्वाहा। अयं मे अस्तो भगवान् अयं मे भगवत्तराः अयं मे विश्ववेश योग्यं शिवाभिर्मरीषणः स्वाहा। एते सहस्रमयुतं भासा मृत्योर्मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे स्वाहा। मृत्यवे स्वाहा मृत्यवे स्वाहा। ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पागे प्राणानां ग्रन्थिरसि रुद्रो माभिशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि स्वाहा। मम मृत्युर्मे आयुर्वर्धतां स्वाहा। तन्नकेशाय विद्महे वाग्विशुद्धाय धीमहि तन्नः शिवः प्रचोदयाय स्वाहा। तन्नकेशाय विद्महे वाग्विशुद्धाय धीमहि तन्नः शिवः प्रीणकेभ्यो नमो वक्षेभ्यो नमामि सखेभ्यो नमामि सखेभ्यः हृदयाय स्वाहा। ॐ ऐं कवचाय स्वाहा। प्रियम्बकं यजामहे सुगन्धिं पुष्टिवर्धना उर्वारुकमिव वन्दना मृत्योर्मुक्षीयमामृतात्। ॐ हुं नेत्रेभ्यो। प्रमुञ्च स्वाहा प्रमुञ्च धन्वनस्तुभयोगाग्नियोग्यां यास्यते अस्यैषवपराता भगवो वप ॐ गः अत्रागी स्वाहा तत्पुरुषाय रत्नहि महादेवाय धीमहि तन्नः शिवः प्रचोदयात् स्वाहा तन्मकेशाय विद्महे वाग्विशुद्धाय धीमहि तन्नः शिवः प्रचोदयात् स्वाहा तन्मकेशाय विद्महे वाग्विशुद्धाय धीमहि तन्नः शिवः प्रचोदयात् स्वाहा सायिष्ठार्थम् अस्त्राभिर्हुनेते ॐ हरहर शिवास्त्राय हुं स्वाहा हरहर शिवास्त्राय हुं स्वाहा ॐ श्रीं फं सुं हुं फट् पार्वदास्त्राय हुं स्वाहा श्रीं फं सुं हुं फट् पार्वदास्त्राय हुं स्वाहा सुरस्वर प्रस्फुर प्रस्फुर घोर घोर धर धनरूप धनरूप चर चर प्रचर प्रचर गग गग बम बम भर्दय भर्दय गादे गादय अघोरास्त्राय हुं स्वाहा सुरस्वर प्रस्फुर प्रस्फुर घोर घोर धर धनरूप धनरूप चर चर प्रचर प्रचर गग गग बम बम भर्दय भर्दय गादे गादे अघोरास्त्राय हुं स्वाहा ॐ क्लीं कृष्णवाससे सिंहवदने महावदने महाभैरवी सर्वशत्रुकर्मविध्वंसिनी परमन्त्रप्रसिद्धिनी ॐ क्लीं कृष्णवाससे सिंहवदने महावदने महाभैरवी सर्वशत्रुकर्मविध्वंसिनी परमन्त्रप्रसिद्धिनी सर्वभूतदमनी सर्वभूतान् बन्धबन्ध सकल ज्वालादिग्गे करालवक्त्रे प्रत्यङ्गे तं ह्रीं हुं फट् स्वाहा ॐ लं शं सूर्यास्त्राय हुं स्वाहा ॐ लं शं सूर्यास्त्राय हुं स्वाहा ॐ आं ह्रीं ह्रूं व्योमास्त्राय स्वाहा ॐ ह्रीं ह्रूं व्योमास्त्राय हुं स्वाहा ॐ श्रीं कृष्णाय गोविन्दाय भूमीशवल्लभाय पराय परमहंसाय परमात्मने परकर्म मंत्र यंत्र तंत्र औषध सहस्राणि सुंदर सुंदर प्रचोन्मोक्षय मोक्षय ओं नमो भगवते महासुदर्शनाय तीर्थे ज्वालापरीताय सर्वदक्षोभणां ब्रह्मणे परञ्ज्योतिषे सहस्राराय हुं स्वाहा ॐ श्रीं कृष्णाय गोपीशवल्लभाय पराय परमहंसाय परमात्मने परकर्म मंत्र यंत्र तंत्र औषध सहस्राणि सुंदर सुंदर प्रचोन्मोक्षय मोक्षय ओं नमो भगवते महासुदर्शनाय तीर्थे ज्वालापरीताय सर्वदक्षोभणाय ब्रह्मणे स्वाहा शिवगायत्री स्वाहा शिवसावित्री स्वाहा निरंजनाय विद्महे निराभासाय धीमहि तन्नः प्रचोदयाय स्वाहा हंसहंसाय विद्महे परमहंसाय धीमहि तन्नो हंस प्रचोदयाय स्वाहा वैश्वानराय विद्महे लाललीलाय धीमहि तन्नो अग्नि प्रचोदयाय स्वाहा नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलगण्डाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमो नमः स्वाहा नमो हिरण्यबाहवे हिरण्यवर्णाय हिरण्यरूपाय हिरण्यपतये अम्बिकापतये उमापतये पशुपतये नमो नमः स्वाहा मध्ये कनकदिग्वायां विलोके मोदेन एका भुतिः। पूर्णाहुतिमुत्तमां जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अतोऽयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति। ॐ महामुहो भगवान् विहाग्नेताय कोण्डयामीश्वर परशिवाय वौषट् स्वाहा। हर हर नमः पार्वतीपतये हर हर महादेवा। தென்னாடுடைய சிவனே போற்றி, எந்நாட்டவருக்கும் இறைவா போற்றி. உபவிஷ்ய பூராகுதிர் குத்வா ஓம் பூ ஸ்வாஹா ஓம் புவ ஸ்வாஹா ஓம் சுவ ஸ்வாஹா ஓம் பூர்புவ சிவ ஸ்வாஹா. ஆதிபாத்திரம் பூர்வதோனிதாய பிராயச்சித்த பிராணாயாமம் பரிசேஷனம். अदितेन वर्गस्थाः अनुपदेन वर्गस्थाः सरस्वतेन वर्गस्थाः देवसवितप्रासावी वन्यस्थमूर्तये नमः। धूपदीपनैवेद्यादिकं दत्त्वा महाधूपमाकरापयामि भूर्भुवः स्वाहा। उद्दीप्यस्व जातवेदो भग्नं सिंहम सदोगस्य मध्यमावजीवनं गतिशो दिश ज्ञानप्रदोय दीपं दृढयामि। भोगीफलसमायुक्तं नागवल्लीकलेवतं कर्पूर्णचूर्णसंयुक्तं ताम्बूलं प्रतिमुच्यतां। तापं माद्यैर्गावो भवन्तु नाः मधु। अहमृतमहानिवेद्यं निवेदयामि। पुराणमहानिवेद्यं निवेदयामि। निवेद्यानन्दमाचनीयं समर्पयामि। कपूरहे तन्नो अग्निः प्रचोदयात् वन्यस्मूर्तये नमः। कपूरनीराञ्जनदीपं दर्शयामि। अनन्तरमाचनीयं समर्पयामि। दिव्यरत्नसासारणीश्वराः कुण्डस्यायां कुम्भं जपहोमसंख्यां समर्पयामि। मुद्रादिं दृढयित्वा अर्घ्यं दत्त्वा परिमाताय पूर्वे वङ्गां भ्रमणे स्वाहा। पश्चिमे विष्णवे स्वाहा। दक्षिणे रुद्रादि स्वाहा। उत्तरे ईश्वरादि स्वाहा। मध्यमेखलायां इन्द्रादित्य स्वाहा। अधोमेखलायां वज्रादित्य स्वाहा। वसस्थाने आग्रापयामि भूर्भुवः आदिर्गावो भवन्तनाः उदीर्यस्व जातवेतो वचनं सिंहन अशोकस्य मध्यमावजीवनं जदिशो दिश ज्ञानप्रदोय दीपं दर्शयामि। अत्राधर्माः प्रजाधर्माः इदावाहं गुलालमहानैवेद्यं निवेदयामि। निवेद्यानन्तरमाचमनीयं समर्पयामि। ओं भवाय देवाय नमः। ओं शर्वाय देवाय नमः। ओं ईशानाय देवाय नमः। ओं पशुपतये देवाय नमः। ओं रुद्राय देवाय नमः। ओं उग्राय देवाय नमः। ओं भीमाय देवाय नमः। महदोर्देवाय नमः। ओं शाम्ब परमेश्वराय नमः। ओं नानाविधपदाङ्गिरिं समर्पयामि। युक्तं नानाविधरेणं कर्पूरनिमित्तं फूलं प्रतिगृह्य योपां पुष्पं वेत पुष्पवान् प्रजावान् पुष्पवान् भवति। चन्द्रमापापां पुष्पं पुष्पवान् प्रजावान् पुष्पवान् भवति। य एवं वेत योपामायतनं वेत आयतनवान् भवति। यो वेदादीश्वरः प्रोक्त वेदां मेघप्रतिष्ठिताः तस्य प्रकटवीरपयपरस्य महीश्वराः। साम्बपरमेश्वराय नमः। कुट्रेऽरुणीश्वरशिवाय नमः। वेदोक्त मन्त्रपुष्पाञ्जलिं समर्पयामि। ओं ॐ सोमो वा एतस्य राज्यमादत्ते यो राजा सम्राज्यो वा सोमेन यजते। देवशिवामेतानि हविगुं शुभवन्ति एतावं चोदै देवानागुं शुभाः। तयैवास्मै शुभां प्रयच्छन्ति तयैनं पुनश्चवन्ति राज्याय देवश्रोताभ्या भवति। तन्नकेशाय विद्महे वाग्विदिताय धीमहि तन्नः शिवः प्रचोदयात्। मङ्गलानि सर्वशिवाय नमः। सर्वमङ्गलाय पूर्वनीराञ्जनदीपं दर्शयामि। अनन्तरमाचमनीयं समर्पयामि। दिव्यरक्षां धारयामि। ओम् अर्घ्यं दत्त्वा पुरोचारं समर्पयामि। प्रार्थ्य देवदेव जगन्नाथ जगदानन्दकालः यावत् रुद्राभिषेकं देहि मे प्रभो। எங்க வந்துருக்கா? நோடி நோடி செலுத்து வரியா? சரி சரி சீக்கிரமா, சரி சீக்கிரமா. त्रिजन्मपापसंघासं एकबिल्वं शिवार्पणम्। ओं शिवासनाय नमः। ओं शिवमूर्तये नमः। ओं शिवाय नमः। ओं महेश्वराय नमः। ओं शंभवे नमः। ओं विनायिने नमः। ओं शशिशेखराय नमः। ओं वामदेवाय नमः। ओं विरूपाक्षाय नमः। ओं महाभं नीललोकितादनं सङ्गराजनं सूरवाणीनं गर्वाणीनं विष्णुवल्लभानं शिवविष्टादन महाभं अंबिकानाथादन महाभं श्रीकण्ठादनं भक्तवत्सलादनं भवादनं शर्वादनं त्रिलोकेशादन महाभं सिद्धिकण्ठादन महाभं शिवाप्रियादन महामुग्रादनं कवर्दिनीनं कामारेयनं अन्धकारसुरुदनादन महाभं गंगाधराधनं ललाटाक्षादनं कालकालादनं कृपानिधीनं भीवादनं वरदगस्तानं मृगवाणीनं जडादनं कैलासवासिनीं महाभं कवचनीनं मुकटोटं विषाङ्गानं त्रिपुरान्तकं भस्मोर्तुलितविग्रहान् सामप्रियादनं स्वरमयादनं त्रिमूर्तनीश्वरादनं महाभं श्वमादनं महापञ्चवक्त्रान् सदाशिवादनं विश्वेश्वरादनं वीरभद्रादनं गणनाथनं वृजादनं हिरण्यतं दुर्दर्शादनं महाभं गिरिसादनं गिरिसादनं अनगादनं भुजङ्गभूषणादनं मृगादनं गिरिधन्वनि गिरिप्रियान् कृतिवासेन महाभं पुराराधयेनं भगवतेन प्रवदादनं मृत्युञ्जयादं शुक्रं जगद्व्यापिनं जगद्गुरवेण व्योमकेशं महासेनं जनकान् रुद्रान् भूतप्रदेस्थानवीन महाभं अगेर्पुत्र्यानं दिगम्बराष्टमूर्तेन शाद्यं शुद्धविग्रहं शाश्वतान् कण्ठप्रसन्नाचानं वासमोजं मृडानं विषवं देवान् महादेवां ज्ञानमावं दक्षाद्बलकरान् बृहन्नेत्रपद्यां विग्रहं सहस्राक्षं सहस्रवतेन अपवर्गप्रदाद्र महाभं आनन्दादनं तारकानं परमेश्वराद्रवं कुण्डयारण्येश्वरपरशिवाद्रमाः नानाविधपरिमళपत्रपुष्पाञ्जलिं समर्पयामि पूर्वविश्वाः प्रोक्ष्य भूगीपटसमायुक्तं नागवनेतरेरथं कपूर्णस्वर्णसंयुक्तं ताम्बूलं प्रतिविश्यत नारीकेरखण्डत्वे कदलीफल विशेषफलवर्गं ताम्बूलमहानिवेद्यं निवेदयामि। योपां पुष्पं वेद पुष्पवान् प्रजावान् विषमान् भवति। चन्द्रमापां पुष्पं पुष्पवान् प्रजावान् विषमान् भवति। य एवं वेद योपामायतनं वेद आयतनवान् भवति। यो वेदादीश्वरः प्राज्ञो वेदान्तेह प्रतिष्ठिताः तस्य प्रकृतिरपरस्य महेश्वरः सामपरमेश्वरादनं चतुर्वेद पारायणं समर्पयामि। सकल राजोपचारां भुजोपचारां भक्तोपचारां समर्पयामि। ओं सर्वे भवन्तः समस्त सन्मङ्गलम् उत्तरोत्तराभिवृद्धिरस्तु। கொண்டையாரண்யேஸ்வர சுவாமியே நமः। திவ்யகமல பாதார சரணார்ப்பணமஸ்து। சிவா திருச்சிற்றம்பலம் புழியர்கோன் பொழித்த புகழியர்கோன் கடல் போற்றி ஆடி இசை கல்மிதப்பின் அணிந்தபிதான் நடி போற்றி வாழி திருநாவலூர் வந்தண்டர் பதம் போற்றி ஊழிமலை திருவாதூர திருத்தால் போற்றி போற்றி சொற்றுணை வேதியன் சோதி மாணவன் ஒற்றுணை திருந்தடி பொருந்த கைத்தொழ கற்றுணை புற்றியோர் கடலில் பாய்ச்சினும் நற்றுணை யாவது நமச்சிவாயவே மந்திரமாவது நீரே வானவர் மேலது நீரே சுந்தரமாவது நீரே துதிக்கப்படுவது நீரே தந்திரமாவது நீரே சமயத்தில் உள்ளது நீரே செந்துவர் வாயுமை பங்கன் திரு ஆளவாயான் திரு நீரே உலகலாம் உடந்து ஓதற்கரியவன் நிலவுலாவிய நீர்மணி வெறியன் அழகில் சொல்லிய நம்பலத்தாழ்வான் மலர் சிலம்படி வாழ்த்தி வணங்குவோம். வான் முகில் வளாது வைக வழிவளம் சுரக்க மன்னன் பொன்முறை அரசு செய்க. உனக்கு என்ன?